श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। साहित्यदर्पणस्य पाठः अनुवर्तते। पूर्वस्मिन् पाठे अस्माभिः अभिधामूलव्यञ्जनायाः स्वरूपं दृष्टं। पुनः अभिधामूलव्यञ्जनायां प्राकरणिकार्थस्य नियमनं कथं भवति इत्युक्ते अभिधा कथं नियम्यते एकस्मिन् अर्थे, पुनः अन्ये अर्थाः ये भवन्ति ते व्यञ्जनया ज्ञायन्ते इति अस्य अभिप्रायः अस्माभिः दृष्टः। तत्र कालो व्यक्तिः स्वरादयः इत्यत्र व्यक्तिपर्यन्तमपि अस्माभिः सोदाहरणं दृष्टमस्ति। अग्रे स्वरः, स्वरस्य विषये काचित् विमतिः अस्ति। काव्ये स्वराणां प्रयोगः भवति वा न वा, तत्र स्वराणां नियामकत्वम् अङ्गीक्रियते वा न वा इत्यत्र विमतिरस्ति। विश्वनाथः अपि तत् एवं प्रतिपादयति। स्वरस्तु वेद एव विशेषप्रतीतिकृत् न काव्ये इति तस्य विषयः न उदाहृतः। संयोगो विप्रयोगश्च इत्यादिषु सर्वेषामपि उदाहरणानि दत्तानि, परन्तु स्वरेण अभिधा नियम्यते इत्यस्य उदाहरणं तेन न दत्तं। तस्य कारणं किमित्युक्ते वेदे एव विशेषप्रतीतिकृत् भवति स्वरः, काव्ये तन्न इति हेतोः काव्यस्य उदाहरणं मया न दत्तम् इति विश्वनाथेन तत् समर्थितमस्ति। इदञ्च केऽपि असहमाना आहुः। काव्ये स्वरः विशेषप्रतीतिकृत् न भवति इत्येतत् केचन न अङ्गीकुर्वन्ति। काव्येषोऽपि स्वराणां नियामकत्वम् अस्ति इति ते प्रतिपादयन्ति। तेषां मतम् एवं प्रतिपादयति विश्वनाथः। स्वरोऽपि काक्वादिरूपः काव्ये विशेषप्रतीतिकृदेव। स्वरः अपि काक्वादिरूपः। इदानीं काकुः इत्युक्ते ध्वनेर्विकारः इति अस्माभिः उच्यते। तादृशः ध्वनेः विकारः अपि कस्मिंश्चिदर्थे अभिधां नियमयति। अतः काव्येऽपि स्वरः विशेषप्रतीतिकृत् एव भवति। अनियामकः इति वक्तुं न शक्यते, नियामकः भवत्येव। उदात्तरूपोऽपि मुनेः पाठोक्तदिशा शृङ्गारादिरसविशेषप्रतीतिकृदेव इति ते समर्थयन्ति। मुनेः नाम भरतमुनेः इत्यर्थः। भरतमुनेः पाठोक्तदिशा। भरतमुनिना किमुक्तं? हास्यशृङ्गारयोः स्वरितोदात्तं, नाम स्वरितः पूर्वं भवति, उदात्तः अनन्तरं भवति स्वरः। वीररौद्र अद्भुतेषु उदात्तस्वरितम्, उदात्तस्वरः पूर्वं, स्वरितस्वरः अनन्तरं। करुणबीभत्सभयानकेषु अनुदात्तस्वरितम् उत्पादयेत्, यत्र आदौ स्वरितः पश्चात् उदात्त इति स्वरितोदात्तः इति उपदेशः तेन दत्तो वर्तते। तत्र यदुक्तं पाठोक्तदिशा शृङ्गारादि रसविशेषप्रतीतिकृदेव इति अङ्गीकरणीयम्। एतद्विषये उदाहरणम् उचितमेव, उदाहरणं देयं। काव्ये प्रतीतिः न भवति, स्वरस्य नियामकत्वं नास्ति इति हेतोः मया उदाहरणं न दत्तम् इति विश्वनाथेन यदुक्तं तद् असमीचीनम्। उदाहरणं तु देयमेव। भरतमुनिना एव एवमुक्तमस्ति इति हेतुः। तत् न, तत् निराकरोति। स्वराः काक्वादयः उदात्तादयः व्यङ्ग्यरूपमेव विशेषं प्रत्याययन्ति। इदानीं काक्वा कुत्रचित् गच्छतु इति वक्तव्यमस्ति, परन्तु मा गच्छतु इति तात्पर्यमस्ति।
तत्र कथमुच्यते गच्छतु इति नोच्यते, गच्छतु गच्छतु इति उच्यते, तदा तु स्वरस्य कश्चन भेदः तत्र दृश्यते एव। तेन मा गच्छ इत्येतत् व्यङ्ग्यरूपेण भासते, न तु वाच्यरूपेण। अतः तत्र अभिधायाः नियामकत्वं नास्ति इति तेषाम् अभिप्रायः भवति। अतः उदात्तादयः वा व्यङ्ग्यरूपमेव विशेषं प्रत्याययन्ति, न खलु प्रकृतोक्तम् अनेकार्थशब्दस्य एकार्थनियन्त्रणरूपं विशेषं। तत्र नानार्थशब्दानां प्रयोगः नास्ति। अतः नानार्थशब्दानां प्रयोगाभावे अभिधानियामकत्वमपि न संगच्छते इति। किञ्च यदि यत्र क्वचित् अनेकार्थशब्दानां प्रकरणादिनियमाभावात् अनियन्त्रितयोः अपि अर्थयोः अनुरूपस्वरवशेन एकत्र नियमनं वाच्यं, तदा तथाविधस्थले श्लेष अनङ्गीकारप्रसङ्गः। वस्तुतः श्लेषालङ्कारे नानार्थशब्दाः न प्रयुज्यन्ते, वयं जानीमः। अभिधामूलव्यञ्जनायामेव नानार्थशब्दानां प्रयोगः भवति। श्लेषे तु वर्तमानस्यैव नाम एकार्थकपदस्यैव अर्थद्वयं तत्र सखण्डरूपेण अखण्डरूपेण वा प्रतीयते न उच्यते एव, यतोहि अभिधा एव उभत्रापि तत्र कार्यं करोति। यदि क्वचित् अनेकार्थशब्दानां, कदाचित् श्लेषेपि अनेकार्थशब्दः प्रयुज्यते, परन्तु तत्र नियामकत्वं न भवति, तादृशसन्दर्भे प्रकरणादिनियमाभावात् यत्र नानार्थशब्दः प्रयुक्तश्चेदपि तत्र प्रकरणादीनां नियामकत्वं नास्ति। तत्र अनियन्त्रितयोः अपि अर्थयोः, अनियन्त्रितयोः कस्यापि अर्थः कोऽपि अर्थः नियन्त्रितः न भवति, कस्मिन्नपि अर्थे अभिधा न नियन्त्र्यते। तादृशसन्दर्भे अनियन्त्रितयोः अपि अर्थयोः अनुरूपस्वरवशेन एकत्र नियमनं वाक्यं। स्वरवशेन कदाचित् तत्र अभिधानियामकाः न भवन्ति, प्रकरणादीनि न भवन्ति, तदा स्वरस्य आधारेणैव अस्य अयमर्थः इति नियमनं कर्तुं शक्यते। परन्तु तत्र श्लेषः अङ्गीकृतः, इदानीन्तनव्यवस्थानुरूपं तत्र श्लेषः अङ्गीकृतः। यत्र अनियन्त्रिततया अर्थद्वयं भवति, उभयत्रापि अभिधा एव, तत्र श्लेषः अङ्गीकृतः। तर्हि तथाविधस्थले स्वरः नियामकः इति यदि उच्यते, तदा श्लेषः तत्र अङ्गीकर्तुं न शक्यते। तेन तथाविधस्थले श्लेषः नास्ति इति वक्तव्यं भवति। न च तथा। अत एव आहुः श्लेषनिरूपणप्रस्तावे, अत एव श्लेषनिरूपणावसरे एवमुच्यते काव्यमार्गे स्वरो न गण्यते इति। एवं काव्ये स्वरस्य नियामकत्वं नास्ति इत्येष एव विश्वनाथस्य अभिप्रायः वर्तते इति अग्रे वदति इति अलम् उपजीव्यानां मान्यानां व्याख्यानेषु कटाक्षनिक्षेपेण। अत एव तेन उदाहरणमपि न दत्तम्। इदानीं कालो व्यक्ति स्वरादयः इति आदिशब्दः प्रयुक्तो वर्तते। आदिशब्देन किं ज्ञायते इत्युक्ते एतावन्मात्रस्तनी इत्यादौ हस्तादिचेष्टादिभिः स्तनादीनां कमलकोरकादि आकारत्वम्। एतावत् इति शब्दः अभिनयेनैव ज्ञायते। एतावदिति बहु दीर्घरूपेण हस्तस्य अभिनयः यदि क्रियते तर्हि बृहत् इत्यर्थः भवति। एतावदेव इति यदि अत्यन्तं न्यूनतया इत्येतत् दर्श्यते तर्हि न्यूनमित्येव अर्थः ज्ञायते। एवम् एतावत् इति शब्दः अभिनयेनैव स्वल्पे वा अथवा बहु यत्र वर्तते तत्र वा नियम्यते इति वक्तुं शक्यते। एवम् अभिनयः अपि नियामकः भवति। एवम् एकस्मिन्नर्थे अभिधया नियन्त्रिते या शब्दार्थस्य अन्यार्थबुद्धिहेतुः शक्तिः सा अभिधामूला व्यञ्जना। इदानीम् एतावत्पर्यन्तम् अस्माभिः संयोगादीनाम् उदाहरणानि दृष्टानि। तत्र कीदृशी स्थितिः? इदानीं सशङ्कचक्रो हरिः इति अस्ति, संयोगस्य उदाहरणमस्ति। तत्र सशङ्कचक्रो हरिः इति संयोगवशात् हरिशब्दस्य विष्णुः इत्यर्थे नियमनं भवति। तर्हि हरिशब्दस्य अन्ये अर्थाः ये सन्ति
कपिः, भेकः, इन्द्रः, सूर्यः इत्यादयः अर्थाः, ते अर्थाः व्यञ्जनया ज्ञायन्ते। अभिधामूलव्यञ्जना इति किमर्थमुच्यते इत्युक्ते मूलतः एते अर्थाः अपि अभिधायाः एव विषयाः भवन्ति। मया एकम् उदाहरणमपि तत्र दत्तमस्ति। रघुवंशमहाकाव्यस्य एकम् उदाहरणं, हरये स्वदेहम् इत्यत्र दिलीपः यथा सिंहस्य पुरतः स्वदेहम् अर्पितवान् इत्येतद् उदाहरणं मया पूर्वस्मिन् पाठे दर्शितमस्ति। तत्र हरये इति हरिशब्दः सिंहार्थे वर्तते। तत्र सिंह इत्यर्थे अभिधा नियम्यते। एवं रीत्या अनेकेषु सन्दर्भेषु अभिधा अन्यान्य अर्थेषु नियम्यते। अतः एव सर्वत्रापि अभिधा एव वर्तते इति हेतोः क्वचित् सन्दर्भे एव एकः अर्थः अभिधया ज्ञायते, अन्ये अर्थाः व्यञ्जनया ज्ञायन्ते। परन्तु मूलतः अभिधा एव सर्वत्र वर्तते इति हेतोः अभिधामूला व्यञ्जना इति तत्र व्यवहारः क्रियते। तथैव अशङ्कचक्रो हरिः इत्यत्रापि हरिशब्दस्य अन्ये अर्थाः विष्णु इत्यर्थे नियमनम् अभिधायाः, अन्ये अर्थाः व्यञ्जनया ज्ञायन्ते। भीमार्जुनौ इत्यत्र अर्जुनः पार्थः इति अस्ति। पार्थः इत्यर्थः अभिधया ज्ञायते, अर्जुनशब्दस्य अन्ये अर्थाः व्यञ्जनया ज्ञायन्ते। कर्णार्जुनौ इत्यत्र कर्णः सूतपुत्रः इति नियमितमस्ति, तेन सूतपुत्रः इत्यर्थः अभिधया। कर्णः इति अन्ये अर्थाः ये सन्ति तस्य शब्दस्य, तत्तु पूर्वं मया विवरणं कृतमस्ति, ते व्यञ्जनया ज्ञायन्ते। स्थाणुः इत्यत्रापि शिवः इत्यर्थे अभिधा, शुष्कवृक्ष इत्यर्थे व्यञ्जना। एवमेव अभिधामूलाव्यञ्जनायाम् अभिधानियामकत्वं सङ्गच्छते। तत्र काव्यस्य एकम् उदाहरणं देयमिति हेतोः विश्वनाथेन एतद् उदाहरणं दत्तं। कस्य रचना इयम् इत्यपि तेन उक्तमस्ति यत् तातपादानां महापात्र चतुर्दश भाषा विलासिनी भुजंग महाकवीश्वर श्री चंद्रशेखर सांधि विग्रहिकाणाम् इति। तस्य तातपादाः एते। तेषाम् एकं पद्यम् एवम् उदाहरणत्वेन दत्तमस्ति। दुर्गालङ्घित विग्रहो मनसिजं सम्मीलयंस्तेजसा प्रोद्यद्राजकलो गृहीतगरिमा विश्वगुव्रतो भोगिभिः नक्षत्रेश कृतेक्षणो गिरिगुरौ गाढां रुचिं धारयन् गामाक्रम्य विभूतिभूषिततनु राजत्युमावल्लभः इति। दुर्गालङ्घित विग्रहः तेजसा मनसिजं सम्मीलयन् प्रोद्यद्राजकलः गृहीतगरिमा भोगिभिः विश्वग्व्रतः नक्षत्रेश कृतेक्षणः गिरिगुरौ गाढां रुचिं धारयन् गाम आक्रम्य विभूतिभूषिततनुः उमावल्लभः राजति इति पद्यस्य अन्वयः। अत्र प्रकरणं नियममस्ति। प्रकरणवशात् अभिधया उमावल्लभः नाम उमानाम्नी काचित् महादेवी राज्ञी, तस्याः वल्लभः भानुदेव नृपतिः बोध्यते। व्यञ्जनया उमावल्लभ इति पदेन उमायाः नाम पार्वत्याः वल्लभः शङ्करः बोध्यते, प्रत्यायते। पश्यामः कथमिति। दुर्गालङ्घितविग्रहः भानुदेव नृपतेः पक्षे एवम् अर्थः भवति। दुर्गैः नाम धन्व मही जल वार्क्ष नृ गिरिमयानि भवन्ति दुर्गाणि। अत्र नरदुर्गेण विशेषतः अलङ्घितः प्रतिरोद्धुम् अपारितः विग्रहः नाम युद्धं यस्य सः दुर्गालङ्घितविग्रहः। दुर्गाणि भित्त्वा अपि रिपुभिः सह योद्धुं समर्थः इत्यर्थः। यद्वा अलङ्घितः इति अव्यवहितः तेन दुर्गव्यवधानं विनैव योद्धुं सः समर्थः इति राजपक्षे अर्थः भवति। दुर्गया नाम पार्वत्या लङ्घितः अर्थत्वेन आक्रान्तः। यतो हि शिवः अर्थरूपः, पार्वती वाग्रूपा।
तेन अर्थत्वेन आक्रान्तः विग्रहः नाम शरीरं यस्य सः दुर्गालङ्घितविग्रहः पार्वतीपरमेश्वरयोः शब्दार्थरूपत्वात् इति शङ्करपक्षे अन्वयः भवति। तेजसा कान्त्या सौन्दर्येण इति राजपक्षे, नयनोत्थज्योतिषा इति शिवपक्षे, मनसिजं कामं कामदेवं सम्मीलयन् पराभवन् इति राजपक्षे भवति, नाशयन् इति शङ्करपक्षे भवति। प्रोद्यद् राजकलः, प्रोद्यत् समुन्नतं राजकं राजसमूहं, लाति राजकलः इति अस्ति, राजकलः लः इत्यस्य लाति वशं नयति, यः सः इति राजपक्षे अर्थः राजकलः इत्यस्य। प्रोद्यन्ती नाम समुदिता राज्ञः, अत्र राजा नाम चन्द्रमा, चन्द्रमसः कला खण्डं यस्य सः इति शङ्करपक्षे। गृहीतगरिमा प्राप्तगौरवः, सर्वविजयित्वात् सः गौरवं प्राप्तवान् इति राजपक्षे। धृतशरीरगौरवः इति शङ्करपक्षे। विश्वक् नाम सर्वतः, व्रतः नाम व्यापृतः, विश्वग्व्रतः। नक्षत्रेश कृतेक्षणः, न क्षत्रेशेषु क्षत्रियवर्येषु राजसु अपि कृतेक्षणः नाम दत्तदृष्टिः, अवज्ञय उपेक्षारूपेण इति राजपक्षे। नक्षत्रेशेन नाम चन्द्रमसा कृतम् ईक्षणं घटितं लोचनं यस्य सः चन्द्रसूर्य अनलमय लोचनत्वात् इति शङ्करपक्षे अर्थः भवति। गिरिगुरौ, गुरुः गुरौ नाम महत्यां, गिरि वाचि गीहि, गीहि इति यद् भवति तत्र गिरि इति वाचि, यद्वा गिरिः हिमालयः, गुरुः मान्यजनः श्वशुरः हिमालयः, यस्य तस्मिन् इति शङ्करे। गाढां समुत्कृष्टां दृढां वा रुचिम् अभिलाषं भक्तिं वा इति राजपक्षे। गिरिगुरौ हिमालये गाढां नाम उत्कृष्टां रुचिम् अभिलाषं तस्य गिरिशत्वात् इति शङ्करपक्षे। गां पृथिवीम् इति राजपक्षे। वृषम् इति शङ्करपक्षे। आक्रम्य पराक्रमेण जित्वा इति राजपक्षे। आरुह्य इति शङ्करपक्षे। विभूतिभूषिततनुः, विभूतिः नाम ऐश्वर्यमपि भवति, ऐश्वर्येण भूषिता सुशोभिता तनुः शरीरं यस्य सः इति राजपक्षे। विभूत्या भस्मना भूषिततनुः इति शङ्करपक्षे। उमावल्लभः, उमायाः तदाख्यमहादेव्याः वल्लभः प्रियः इति राजपक्षे। उमायाः पार्वत्याः वल्लभः इति शङ्करपक्षे। राजति शोभते इति। एवम् उभयत्रापि अन्वयः भवति। अत्र प्रकरणेन अभिधया उमावल्लभशब्दस्य उमानाम्नी महादेवी तद्वल्लभभानुदेवनृपतिरूपे अर्थे नियन्त्रिते, व्यञ्जनया एव गौरीवल्लभरूपः अर्थः बोध्यते इत्युक्तम्। प्रकरणेन अभिधया उमावल्लभशब्दस्य उमानाम्नी महादेवी, अत्र प्रकरणवशात् उमावल्लभशब्दः प्रधानतया भानुदेवनृपतौ अन्वेति, व्यञ्जनया गौरीवल्लभरूपे अर्थे अन्वेति। एवमेव अन्यत्रापि बोध्यम्। एवम् अभिधामूला व्यञ्जना निरूपिता विश्वनाथेन। अग्रे लक्षणामूला व्यञ्जनां निरूपयति। लक्षणोपास्यते यस्य कृते तत्तु प्रयोजनम्।
यदा प्रत्याह्यते सा स्यात् व्यञ्जना लक्षणाश्रया। यस्य कृते लक्षणा उपास्यते तत् प्रयोजनं तु यया प्रत्याह्यते सा लक्षणाश्रया व्यञ्जना स्यात् इति अन्वयः। यस्य कृते इत्यस्य कोऽर्थः प्रयोजनस्य कृते, यतोहि प्रयोजनम् उद्दिश्यैव तथा प्रयोगः क्रियते। प्रयोजनस्य निमित्ते नाम यत् प्रयोजनबोधनाय लक्षणा नाम प्रयोजनवती लक्षणा समुपास्यते आश्रीयते। वाचकशब्दे सत्यपि यत् निमित्तीकृत्य शब्दः लाक्षणिकत्वेन प्रयुज्यते इत्यर्थः अत्र। तत् तथाविधं प्रयोजनं फलं यया वृत्त्या प्रत्यायते प्रतीतिविषयी क्रियते सा तादृशी प्रयोजनप्रत्यायिका वृत्तिः लक्षणाश्रया भवति, लक्षणामूला व्यञ्जना स्यात्। अत्र गंगायां घोषः इत्यादौ जलमयादि अर्थबोधनात् अभिधायां तटादि अर्थबोधनाच्च लक्षणायां विरतायां यया शीतत्वपावनत्वादि अतिशयादिः बोध्यते सा लक्षणामूला व्यञ्जना भवति। गंगायां घोषः इति प्रयोगः। सत्यपि वाचकशब्दे यत् सूचनार्थं शब्दः लाक्षणिकत्वेन प्रयुज्यते तस्य प्रयोजनस्य प्रत्यायिका वृत्तिः लक्षणाश्रया व्यञ्जना भवति। स्मरामः वयं मम्मटाचार्यस्य या उक्तिरस्ति, प्रयोजनं तु व्यञ्जनाव्यापारगम्यमेव इत्युक्तमस्ति तेन। तादृशं च प्रयोजनम् अभिधया न बोध्यते तस्य सङ्केतितत्वाभावात्, नाभिधा समयाभावात् इति मम्मटाचार्येण उक्तम्। लक्षणयापि न बोध्यते हेत्वभावात्। लक्ष्यार्थः मुख्य एव न, तत्र बाधः अपि न। तथा प्रयोगे प्रयोजनमेव अस्ति, न तु शब्दः स्खलद्गतिः भवति। यथा गंगाशब्दः प्रवाहरूपे अर्थे सबाधः इति तात्पर्योपपत्तये तटम् अर्थं लक्षयति। तद्वत् यदि तटेपि सबाधः स्यात् तदा प्रयोजनं लक्षयितुं शक्यते। नाम गंगातटे घोषः इत्येष प्रयोगः यदि बाधितः तदा तदग्रिमं शीतत्वपावनत्वादि अतिशयः यः वर्तते सः लक्षितः स्यात्, परन्तु तथा नास्ति। गंगाशब्दार्थस्य तटस्य पावनत्वादिलक्षणीयैः सम्बन्धः एव नास्ति। तद्योगः इति सम्बन्धः अपेक्षते खलु मुख्यार्थलक्ष्यार्थयोः, तन्नास्ति। प्रयोजने लक्ष्ये तस्य पुनः एकं प्रयोजनं वक्तव्यं भवति। इदानीं शीतत्वपावनत्वादिः यदि लक्ष्यते इति वदेम वयं, लक्षणाविषयः इति यदि वदेम, तर्हि तस्य अन्यत् किमपि प्रयोजनं वक्तव्यं खलु। पुनः तत्रापि लक्षणीयत्वमेव भवति, पुनः तस्य अन्यत् प्रयोजनं वक्तव्यं भवति। एवमेव यदि प्रयोजनं चेत् लक्ष्यते चेत् तत् प्रयोजनान्तरेण तदपि प्रयोजनान्तरेण इति प्रकृत अप्रतीतिकृत अनवस्था स्यात्। प्रयोजनेन सहितं लक्षणीयं न युज्यते, ज्ञानस्य विषयो ह्यन्यः फलमन्यदुदाहृतं, तेन विशिष्टे लक्षणा नैवं विशेषास्युस्तु लक्षिते इत्यादि काव्यप्रकाशे उक्तमस्ति। तदेव विश्वनाथेन संक्षिप्ततया अत्र प्रतिपादितं वर्तते। एवं शाब्दी व्यञ्जना निरूपिता। इतः परम् आर्थी व्यञ्जनां निरूपयति विश्वनाथः। वक्तृबोद्धव्य वाक्यानाम् अन्यसन्निधिवाच्ययोः प्रस्तावदेशकालानां काकोः चेष्टादिकस्य च वैशिष्ट्यादन्यमर्थं वा बोधयेत् सा अर्थसम्भवा। वक्तृबोद्धव्यवाक्यानाम् अन्यसन्निधिवाच्ययोः प्रस्तावदेशकालानां काकोः चेष्टादिकस्य च वैशिष्ट्यात् या अन्यम् अर्थं बोधयेत् सा अर्थसम्भवा व्यञ्जना इति ज्ञेयम् इति अन्वयः भवति।
तत्र वक्तृ वाक्य प्रस्ताव देश काल वैशिष्ट्यस्य एकमेव उदाहरणं दत्तम्। वक्ता नाम उच्चारयिता, स च बोद्धव्यः नाम श्रोता, बोध्यते यः सः बोद्धः। स च वाक्यं नाम वक्तुः वचनं, तेषां वैशिष्ट्यात् इत्यस्य प्रत्येकम् अभिसम्बन्धः अत्र ज्ञेयः। वक्तृवैशिष्ट्यात्, बोद्धव्यवैशिष्ट्यात्, वाक्यवैशिष्ट्यात् इति अन्यसन्निधिवाच्ययोः, अन्यस्य नाम बोद्धव्य वाक्यातिरिक्तस्य सन्निधिः, सन्निधानं, परसन्निधानं, योग्यजनसन्निधानम् इत्यपि अत्र वक्तुं शक्यते। सा च वाच्यम् अभिप्रेतार्थसम्बन्धः तेन लक्ष्यव्यङ्ग्ययोरपि सङ्ग्रहः तयोः वैशिष्ट्यात्। प्रस्तावदेशकालानां, प्रस्तावः नाम प्रकरणं, देशः स्थानं, कालः समयः, तेषां वैशिष्ट्यादि इति तद्भवति। तेषामपि वैशिष्ट्यात् व्यञ्जना भवति। काकोः विकृतस्वरस्य, चेष्टादिकस्य, चेष्टा अङ्गभङ्गादिः भवति, तत्र आदिपदात् निश्चेष्टत्वादिश्च गृह्यते, तेषामपि वैशिष्ट्यात् व्यञ्जना भवति। या वृत्तिः अन्यत् नाम उपस्थितेतरम् अर्थं, यः अर्थः उपस्थितः भवति तदितरम् अर्थम् आशयं बोधयेत्, जनयेत्, सा वृत्तिः अर्थसम्भवा। अर्थः सम्भवः नाम उत्पत्तिः यस्याः सा आर्थिव्यञ्जना इति तात्पर्यं ज्ञेयम्। या हि खलु वक्त्रादिवैशिष्ट्यात् साधारणतः यत्किञ्चित् वैलक्षण्यात् हेतोर्वा उपस्थितेतरम् अर्थं बोधयति, सा आर्थिव्यञ्जना इति तात्पर्यं ज्ञेयम्। अर्थः तात्पर्यं तद्गतत्वात् इयम् आर्थी इत्युच्यते। तत्र उदाहरणम् एवं दत्तमस्ति। कालो मधुः कुपित एष च पुष्पधन्वा, धीरा वहन्ति रतिखेदहरा समीराः, केलीवनीयमपि वञ्जुलकुञ्जमञ्जुः, दूरे पतिः कथय किं करणीयमद्य। अत्र तत्र वक्त्रादि वैशिष्ट्ये एवं वक्ता च वाक्यञ्च प्रस्तावश्च देशश्च कालश्च तेषां वैशिष्ट्ये साधारणतः सर्वेषामपि अत्रैव उदाहरणं वर्तते। कालः समयः, मधुः वसन्तः, कालो मधुः, कः कालः वर्तते? वसन्तकालः वर्तते। एषः पुष्पधन्वा, अग्रे दृश्यमानः अनुभूयमानः पुष्पधन्वा मन्मथः, कुपितः क्रुद्धः वर्तते। धीराः वहन्ति रतिखेदहराः समीराः, धीराः नाम मन्दाः, अत एव रतिखेदहराः, सुरतपरिश्रमस्य निवारणं ये कुर्वन्ति। समीराः नाम मारुताः वहन्ति। इयं केलीवनीयमपि वञ्जुलकुञ्जमञ्जुः इति अस्ति। इयं पुरोगता केलिवनी, क्रीडा क्षुद्रवनम्, अल्पं वनम्। अपि च वञ्जुलकुञ्जमञ्जुः, वञ्जुलस्य नाम अशोकस्य कुञ्जेन तन्मूलस्थलतादिग्रहेण, मञ्जुः नाम मनोहरा, दूरे विप्रकृष्टस्थले पतिः इति अद्य एतादृशे अवसरे किं करणीयं कथय इति श्लोकस्य तात्पर्यम्। अत्र एतं देशं प्रति शीघ्रं प्रच्छन्नकामुकः त्वया प्रेष्यतामिति सखीं प्रति कयाचित् व्यज्यते इति व्यङ्ग्यस्य स्वरूपमत्र उक्तमस्ति। यत्र अहमस्मि तं देशम्, एतं देशं, स्थानं प्रति क्षिप्रमेव त्वया प्रच्छन्नकामुकः, प्रच्छन्नं कामयते असौ इति प्रच्छन्नकामुकः, तादृशः प्रेष्यताम् इति सखीं प्रति कयाचित् उच्यते इत्येतत् व्यज्यते। इति वक्त्रादिवैशिष्ट्यवशादिति यत्र वक्त्री नायिका तस्याः कामुकत्वं वैशिष्ट्यम्
वाक्यस्य रिरंसाबोधकत्वं यदस्ति प्रस्तावस्य रतिकथाप्रसङ्गः देशकालयोश्च नितान्त उद्दीपकत्वं तत्तत् साधारणतः वैशिष्ट्यम् अत्र भवति। अतः वक्तृ वाक्य प्रस्ताव देश काल वैशिष्ट्यानि अत्रैव पद्ये सन्ति इति विश्वनाथेन एतदेकमेव उदाहरणं दत्तमस्ति एतेषां समेषामपि वैशिष्ट्यस्य उदाहरणत्वेन। बोद्धव्यवैशिष्ट्ये तत्र बोध्यते यः सः बोद्धव्यः तस्य वैशिष्ट्येनापि व्यञ्जना भवति। तत्र पूर्वमपि तत्पद्यं पठितमेव। निःशेषच्युतचन्दनं स्तनतटं निर्मृष्टरागोधरो नेत्रे दूरमनञ्जने पुलकिता तन्वी तवेयं तनुः मिथ्यावादिनि दूति बान्धवजनस्याज्ञातपीडागमे वापीं स्नातुमितो गतासि न पुनस्तस्याधमस्यान्तिकम्। अत्र नायकम् उपानेतुं प्रेषितां किन्तु तत्सम्भोगविमर्दनाङ्ग अङ्गरागां समागतां दूतीं प्रति कस्याश्चित् वियोगिन्याः ईर्ष्या उक्तिः इयम्। मिथ्यावादिनि बान्धवजनस्य अज्ञातपीडागमे दूती तव स्तनतटं निःशेषच्युतचन्दनम् अधरः निर्मृष्टरागः नेत्रे दूरम् अनञ्जने इयं तन्वी तनुः पुलकिता अतः इतः स्नातुं वापीं गता असि पुनः तस्य अधमस्य अन्तिकं न इति अन्वयः पद्यस्य। तत्र मिथ्यावादिनी मया बहु प्रसादितोऽपि सः नायातः त्वया इति अलीकं वदति भाषते। तच्छीला या भवति सा मिथ्याभाषिणी मिथ्यावादिनी संबोधनशब्दः मिथ्यावादिनी। बान्धवजनस्य मद्विधसखीजनस्य अज्ञातपीडागमे अज्ञातः न ज्ञातः न गणितः पीडायाः नाम दुःखस्य आगमः उद्भवः मया एवं कृते सति कथं मम सख्युः मनसि पीडा जायते इति अज्ञात्वा न गणितमित्यर्थः। हे दूति इति पुनः संबोधनशब्दः। हे सन्देशहारिणि तव स्तनतटं कुचप्रान्तसमदेशः निःशेषच्युतचन्दनं निःशेषेण नाम साकल्येन पतितः चन्दनलेपः अधरः निम्नोष्टः निर्मृष्टरागः निःशेषेण प्रोञ्छितः मार्जितः रागः अलक्तकरक्तिमा यस्मात् तत् तथाभूतः नाम सम्पूर्णतया रक्तवर्णः गतः इति तात्पर्यमस्ति। नेत्रे दूरं नाम प्रान्तभागे अनञ्जने कज्जलरहिते वर्तेते। इयं पुरोगता तन्वी कृशा पूर्वमेव कृशा वर्तते। तन्वी तनुः इत्यस्यैव देहः इत्यर्थः। तत्रापि पुनः तन्वी इति शब्दः प्रयुक्तः नाम अत्यन्तं कृशतनुः शरीरयष्टिः पुलकिता सञ्जाता रोमाञ्चिता। अतः मत्सकाशात् स्नातुं वापीं गतवती। काचित् दीर्घिका नाम वापी इत्युक्ते यत्र जलं भवति स्नानं कर्तुं शक्यते तादृशं। कूपः नाम अत्यन्तं गभीरः भवति परन्तु वापी दीर्घिका इत्यर्थः। दीर्घिकां गता याता असि पुनः तस्य अधमस्य अन्तिकं न गता कृतापराधस्य तस्य अन्तिकं न गतवती। अत्र तदन्तिकमेव रन्तुं गतासि इति विपरीतलक्षणया लक्ष्यम्। तस्य च रन्तुमिति व्यङ्ग्यं प्रतिपाद्यं दूतीवैशिष्ट्यात् बोध्यते। इदानीं दूतीं प्रति सा वदन्ती अस्ति अतः बोद्धव्यं दूती एव बोद्धव्या श्रोत्री।
तस्याः वैशिष्ट्यादेव एवम् उच्यमानमस्ति। अनेन किं भवति? तन्तिकमेव रन्तुं गतासि, वाच्यं किम् अत्र? वापीं स्नातुमितो गतासि, न पुनस्तस्य अधमस्यान्तिकं, तस्य अधमस्यान्तिकं न गतासि इत्येष वाच्यार्थः। परन्तु तदन्तिकमेव रन्तुं गतासि इति विपरीतलक्षणया लक्ष्यार्थः भवति। तस्य च रन्तुमिति व्यङ्ग्यं प्रतिपाद्यं दूतीवैशिष्ट्यात् भवति इति बोद्धव्यवैशिष्ट्यस्य इदमुदाहरणं भवति। अग्रे अन्यसन्निधि वैशिष्ट्ये यथा तस्य उदाहरणं भवति। अन्यसन्निधि वैशिष्ट्ये पश्य निश्चल निस्पन्दा बिसिनीपत्रे राजते बलाका निर्मल मरकतभाजन परिस्थिता शंखशुक्तिरिव। पश्य बिसिनीपत्रे निश्चल निस्पन्दा बलाका निर्मल मरकतभाजन परिस्थिता शंखशुक्तिः इव राजते इति पद्यस्य अन्वयः। गाथा सप्तशत्याम् इयं गाथा वर्तते इति वदन्ति। तत्र जनागमनशङ्कया प्रियं प्रति उदासीनं रन्तुम् अनासक्तः यः प्रियः वर्तते तं प्रति उदासीनम् उपनायकं प्रति कस्याश्चित् उक्तिः भवति। उपनायकं प्रति उक्तिः यः रन्तुम् अनासक्तः। पश्य बिसिनीपत्रे नाम कमलपत्रे निश्चल निस्पन्दा। निश्चला नाम शरीरक्रियाशून्या, निस्पन्दा अवयवक्रियाशून्या अपि वर्तते। तत्र किञ्चित् चलति इत्यस्य अयमर्थः भवति यत् देशान्तरप्रापणं पदन्यासः यदा क्रियते तदा देशान्तरप्रापणं भवति, सः चलनमित्युच्यते तत्। परन्तु स्पन्दः इत्युक्ते स्पदि किञ्चित् चलने इति धातोः तत्र यत्र वर्तते तत्रैव कम्पः जायते चेत् स्पन्दः इति सामान्यतया उच्यते। तेन अत्र द्वयमपि नास्ति, चलनमपि नास्ति, स्पन्दः अपि नास्ति। बलाका पक्षी निर्मल मरकतभाजन परिस्थिता। निर्मलं स्वच्छमित्यर्थः। मरकतः नीलमणिः, भाजनं तन्निर्मितं पात्रं, तत्र परिस्थिता आसीना शङ्खशुक्तिः, शङ्खघटित शुक्त्याकारपात्रम् इव राजते इत्यस्य शोभते इत्यर्थः। अत्र विवृणोति एनं पद्यं। बलाकायाः निस्पन्दत्वेन विश्वस्तत्वं, स्पन्दः अपि नास्ति इत्यनेन विश्वासयोग्यत्वं तत्र भवति। विश्वासः अत्र कर्तुं शक्यते, यः कोऽपि नागच्छति इति विश्वस्तुं शक्यते। एवं विश्वस्तत्वं तेन देशस्य विजनत्वं, तत्र केऽपि नागच्छन्ति। यदि केऽपि आगच्छन्ति, आगमनस्य सम्भावना अस्ति, तर्हि बलाकापक्षी एवं निष्पन्दरूपेण उपवेष्टुं न शक्नोति। अत एव पूर्वमपि तत्र जनाः नागच्छन्ति स्म। यतोहि पूर्वम् आगच्छन्ति चेदपि इदानीमपि आगच्छेयुः इति शङ्का भवति। अतः तथा निष्पन्दत्वेन सः उपवेष्टुं न शक्नोति। तेन सदापि विजनत्वम्। अतः सङ्केतस्थानम् एतत् इति कयापि सन्निहितं प्रच्छन्नकामुकं प्रति उच्यते। अत्रैव स्थाननिर्जनत्वरूपं व्यङ्ग्यार्थवैशिष्ट्यं प्रयोजनं भवति। स्थानस्य निर्जनत्वरूपं व्यङ्ग्यार्थवैशिष्ट्यम्। अत्र विजनत्वं निर्जनत्वमेव वर्तते इत्येतदेव अत्र व्यङ्ग्यार्थत्वेन स्वीकरणीयः। अग्रे काकुः भिन्नकण्ठध्वनिर्धीरैः काकुरित्यभिधीयते इति अस्ति। ध्वनेः विकारः काकुः इति उच्यते। एतद्वैशिष्ट्येपि एकमुदाहरणमेव दत्तम्। गुरुपरतन्त्रतया बत दूरतरं देशमुद्यतो गन्तुम् अलिकुलकोकिलललिते नैष्यति सखी सुरभिसमयेऽसौ इति अस्ति। हे सखी, गुरुपरतन्त्रतया दूरतरं देशं गन्तुम् उद्यतः असौ अलिकुलकोकिलललिते सुरभिसमये न एष्यति इति पद्यस्य अन्वयः। हे सखी,
गुरुपरतन्त्रतया गुरुजनानाम् अधीनतया गुरुजनाधीनः वर्तते इति हेतोः दूरतरं विप्रकृष्टतरं बहुदूरं देशं स्थानं गन्तुम् उद्यतः असौ मम भर्ता अलिकुलकोकिलललिते अलिकुलेन नाम भ्रमरगणेन कोकिलेन पिकेन तयोः गानेन ललिते नाम मनोहारिणि मनोरमे सुरभिसमये वसन्तकाले न एष्यति न आगमिष्यति इति वाच्यार्थः यतोहि नैष्यति सखी इति शब्दतः उक्तमस्ति तेन न आगमिष्यति इत्येव वाच्यार्थः भवति व्यङ्ग्यार्थः कः अत्र काव्ये न एष्यति नैष्यति अपि तर्हि एष्यत्येव इति काक्वा व्यज्यते इति वृत्तौ विश्वनाथेन उक्तं न एष्यति अपि इति प्रश्ने तर्हि एष्यत्येव इति काक्वा व्यज्यते निषेधाभिप्रायेण विधिरूपः अर्थः व्यज्यते प्रवासपरपतिकायाः कस्याश्चित् सखीं प्रति इदं कथनं भवति अग्रे चेष्टा वैशिष्ट्येन व्यङ्ग्यार्थप्रतीतेः उदाहरणम् एवमस्ति संकेतकालमनसं विटं ज्ञात्वा विदग्धया हसन्नेत्रार्पिताकूतं लीलापद्मं निमीलम् विदग्धया विटं संकेतकालमनसं ज्ञात्वा हसन् नेत्रार्पिताकूतं लीलापद्मं निमीलितम् इति पद्यस्य अन्वयः विदग्धया निपुणया विटं नाम उपपति संकेतकालमनसं संकेतकाले अस्य मनः अस्ति इति ज्ञात्वा संकेतकालं ज्ञातुम् इच्छोः तस्य हसन् नेत्रार्पिताकूतं हसति ये नेत्रे विकसति ये नयने ताभ्याम् अर्पितं नाम सूचितम् आकूतं नाम अभिप्रायः लीलापद्मं तत् सूचयितुं क्रीडाकमलं निमीलितं संकोचितम् अत्र व्यङ्ग्यार्थप्रतीतिः कथं भवति अत्र संध्या संकेतकाल इति निमीलनादिचेष्टया कयाचित् द्योत्यते इति स्पष्टीकृतमस्ति संध्या नाम सायं संकेतकालः इति पद्मनिमीलनादिचेष्टया कमलसङ्कोचनादिचेष्टया नेत्रविस्तारेणापि कयाचित् नायिकया द्योत्यते अत्र नेत्रार्पित अकृतत्वमेव चेष्टा वैशिष्ट्यम् अत्र नेत्रविस्तारेण सहर्षस्वीकारः व्यज्यते तथा पद्मसङ्कोचनेन सायं संकेतकालः इति च व्यज्यते यतोहि सायं समये सूर्यास्ते जाते पद्मसङ्कोचः भवति इति तु लोके वर्तत एव तेन लीलापद्मं निमीलितं लीलापद्मस्य निमीलनद्वारा सन्ध्याकाल एव संकेतसमयः इति तया सूचितम् अत्र चेष्टा नाम निमीलनरूपचेष्टा लीलापद्मस्य सङ्कोचनं यत् कृतं तया सा चेष्टा अत्र व्यञ्जकः भवति इति एवं वक्त्रादीनां व्यस्तसमस्तानां वैशिष्ट्ये बोधव्यम् एवमेव अन्येषामपि उदाहरणानि काव्यतः अस्माभिः ज्ञेयानि अग्रे अर्थानामपि त्रैविध्यं नाम एतेषां वैशिष्ट्यम् इति यदुक्तमस्ति अत्र प्रत्येकमपि अर्थानां त्रैविध्यात् नाम वाच्य लक्ष्य व्यङ्ग्यभेदेन त्रैविध्यं यदस्ति अर्थस्य तेन पुनः एतत् सर्वमपि त्रैविध्यं भजते तं विचारं वयम् अग्रिमपाठे पश्यामः।
सर्वेभ्योऽपि धन्यवादाः।